श्रीकृष्णनामाष्टकं निखिलश्रुतिमौलिरत्नमाला द्युतिनीराजितपादपङ्कजान्त अयि मुक्तकुलैरुपास्यमानं परितस्त्वां हरिनाम संश्रयामि। जयनामधेयमुनिवृन्दगेय हे जनरञ्जनाय परमाक्षराकृते त्वमनादरादपि मना उदीरितं निखिलोग्रतापपटलीं विलुम्पसे यदा भासोऽप्युद्यन् कवलितभवद्ध्वान्तविभवो दृशं तत्त्वान्धानामपि दिशति भक्तिप्रणयिनीं जनस्तस्योदात्तं जगति भगवन्नामतरणे कृतीते निर्वुक्तं क इह महिमानं प्रभवति यद्ब्रह्म साक्षात् कृतिनिष्ठयामि विनाशमायाति विना न भोगैः अपैति नाम स्फुरणेन तत्ते प्रारब्धकर्मेति विरौति वेदः अगदमनयशोदानन्दनो नन्दसूनो कमलनयन गोपीचन्द्रवृन्दावनेन्द्राः प्रणतकरुणकृष्णाभित्यनेकस्वरूपे त्वयि मम रक्तिरुच्चैर्वर्धतां नामधेय वाचो वाचकमित्युदेति भवतो नाम स्वरूपद्वयं पूर्वस्मात् परमेव हन्तकरुणा तत्रापि जानीमहे यस्तस्मिन् विहिता परादनिवः प्राणी समन्तात् भवेत् आस्येनेदमुपास्य सोऽपि हि सदा नन्दाम्बुधौ मञ्जति सूदिताश्रितजनातिराशये रम्यचित्वनसुखस्वरूपिणे नाम गोकुलमहोत्सवाय ते कृष्णपूर्णवपुषे नमो नमः। नारदवीणोज्जीवनसुधोर्मि निर्यासमाधुरीपूर त्वं कृष्णनाम कामं स्फुर मे रसेन सदा इति श्रीरूपगोस्वामी विरचित स्तवमालायां श्रीनामाष्टकं सम्पूर्णम्।